शिवशिव शम्भोः आज्ञया अद्य ब्रह्मणः श्वेतवराहकल्पे अष्टाभिकंशतितमे जम्बूद्वीपे भारतखण्डे दक्षिणे पार्श्वे शकाब्दे व्यवहारिके षष्ठीसंवत्सराणां मध्ये इदानीं कुरोधि नाम संवत्सरे दक्षिणायने वर्ष ऋतु सिंहमासे कृष्णपक्षे मंगलकर त्रयोदश्यां शुभतिथौ वासरः वासरस्तु अस्मिन् स्थिर वासर संयुक्तायां शुभनक्षत्र शुभयोग शुभकर्ण शुभलग्न शुभमुहूर्त एवं गुण सकल षड्गुण विशेषेण विशिष्टायाम् अस्यां मंगलकर त्रयोदश्यां शुभतिथौ अस्य देवदेवस्य महादेवस्य अखिलाण्डकोटि ब्रह्माण्ड नायकस्य अकार उकार मकार ओंकार प्रणवाकार स्वरूपकर्गस्य एकदन्तस्य शूर्पकर्णस्य कपित्त नालिकेर प्रियस्य जन्मूढिकारुडस्य विघ्नविच्छेदनस्य आदिव्याधिनाशकस्य इक्विदन्तस्य सर्पहान्त क्षेत्रे निवासभूतस्य श्रीमते शक्ति महागणपतेः अनुग्रहप्रसादात् सहस्राण्डेश्वर सूरपद्म सिंहमुख भानुगोपादि अनेक विध दैत्य उन्मूलनस्य माहेन्द्र प्रार्थनांगीकृत देवसेना वामभागस्य स्वेच्छा स्वीकृत वल्ली देवी विलसित दक्षभगस्य आर्तिकरः कार्तिकेयः परब्रह्मण्यभूत नानाविधनामालङ्कृतस्य षट्कोणमध्यलयस्य षण्डत्वपरिकारकस्य मयूरवाहनस्य कुक्कुटध्वजस्य अस्मिन् क्षेत्रे निवासभूतस्य श्रीमते वेल्मुरुग सुब्रह्मण्य स्वामिनः अनुग्रहप्रसादात् अस्मिन् यजमानस्य इष्टदेवतानां कुलदेवतानाम् अनुग्रहप्रसादात् नामनक्षत्रे नामराशोदस्य हरिना सीट नामराशोदस्य जन्मनक्षत्रे जन्मराशोपसात् अस्मिन् आलयस्य निर्वाहकाणाम् आलयस्य कैङ्कर्यपराणां सर्वेषां वाक्सकायिनां समस्तकार्य आनुकूल्यता प्राप्ति सिद्ध्यर्थम् अस्मिन् समस्त दोषनिवारणार्थता सिद्ध्यर्थम् अस्मिन् नामनक्षत्रे नामराशोदस्य जन्मनक्षत्रे जन्मराशोद्भवस्य अस्मिन् वेंकटेशनामधेयस्य नामनक्षत्रे नामराजस्य विश्वनाथनामधेयस्य नामनक्षत्रे नामराजस्य वरदराजनामधेयस्य सिद्धायनामधेयस्य वेंकटेशनामधेयस्य सुब्रह्मण्यनामधेयस्य सिद्धायनामधेयस्य एवीबीएस पळनिस्वामीनामधेयस्य कार्तिकेयनामधेयस्य विश्वनाथनामधेयस्य भूपतिनामधेयस्य वरदराजनामधेयस्य नेताजीनामधेयस्य एसपी राजेन्द्रनामधेयस्य कुप्रङ्गनामधेयस्य उत्तमलिङ्गनामधेयस्य श्रीनिवासनामधेयस्य वेंकटेशनामधेयस्य सुब्रह्मण्यनामधेयस्य कदरिब्रह्मनामधेयस्य आवयोः सककुटुम्बानां सममकर्णिकोत्रोद्भवस्य हस्तं गणस्य विश्वनाथनामधेयस्य